गीतावतारस्य 2000 धर्मस्य नाम्ना संप्रदायस्य निर्माणं न जातम्। अस्मात् कारणात् गीतासम्प्रदायः सीमामुक्तः अस्ति। तस्मिन् काले विश्वबुद्धिवैभवसंसारे एकमेव शास्त्रं गुञ्जायमानमासीत्। उपनिषदां सारं गीता। मोक्षस्य समृद्धेः च स्रोतः गीता। शास्त्राध्ययनापेक्षया तस्य श्रवणम् अधिकं लाभदायकम् अस्ति। कुतो हि उच्चारणस्य शुद्धता विचारविषये मनसः एकाग्रता विच्छिन्ना भवति। एतस्मात् कारणात् सरलभाषायां रूपान्तरिताः यथार्थगीतायाः CD नाम सान्द्रमुद्रिकाः भवतः सेवायां सन्ति प्रस्तुताः। एतासां श्रवणेन न केवलं शिशुजनाः अपितु सर्वे जनाः परमात्मनः शुभसंस्कारैः समारोपिताः भविष्यन्ति। भवतः भवनस्य प्राङ्गणस्य च वायुमण्डलमपि तपोभूमिवत् सुरभितं भविष्यति। श्री परमात्मने नमः। यथार्थ गीता श्रीमद्भगवद्गीता अथ 8मोऽध्यायः। सप्तमाध्यायस्य अन्ते योगेश्वरेण श्रीकृष्णेन उक्तं यत् पुण्यकर्म नाम नियतकर्म नाम आराधनां कर्तारः योगिनः सर्वपापेभ्यः मुक्ताः तद्व्याप्तं ब्रह्म जानन्ति। अर्थात् कर्म किमप्येतादृशं वस्त्वस्ति यत् व्याप्तब्रह्मणः ज्ञानं कारयति। तत्कर्म सम्पादकाः व्याप्तं ब्रह्म सम्पूर्णं कर्म सम्पूर्णमध्यात्म सम्पूर्णमधिदैवम् अधिभूतमधियज्ञसहितञ्च मां जानन्ति। अतो हि कर्म किमप्येतादृशं वस्त्वस्ति यदेभिः परिचयं कारयन्ति। ते योगिनः अन्तकालेऽपि माम् एव जानन्ति। तेषां ज्ञानं कदापि विस्मृतं न भवति। अस्मिन् प्रकरणे अर्जुनः अस्य अध्यायस्य प्रारम्भे तेषां शब्दानां पुनरावृत्तिं कुर्वन् प्रश्नं प्रस्तौति। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते। हे पुरुषोत्तम, किमस्ति तद्ब्रह्म, किमस्ति अध्यात्म, किमस्ति कर्म, अधिभूतमधिदैवञ्च किं कथ्यते। अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। हे मधुसूदन, अत्र किमस्ति अधियज्ञं तथा अस्मिन् शरीरे कथं विराजते। एतत् सिद्धमस्ति यद् अधियज्ञम् अर्थात् यज्ञस्य अधिष्ठाता कोऽपि दृशः पुरुषः अस्ति यो
मनुष्यशरीरम् आधाररूपेण स्वीकरोति तैः समाहितचित्तैः पुरुषैः तत्समये भवान् कथं समायाति ज्ञानकोटौ? एतेषां 7 संख्याङ्कप्रश्नानां निर्णयं दातुं योगेश्वरः श्रीकृष्णः समवोचत्। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्मसंज्ञितः। अक्षरं ब्रह्म परमं नाम यद् अक्षयमस्ति यस्य क्षयः न भवति तदेव परमं ब्रह्म समुच्यते। स्वभावो अध्यात्ममुच्यते नाम स्वस्मिन् स्थिरो भावः एव अध्यात्म अर्थात् आत्मनः आधिपत्यमस्ति। इतः पूर्वं सर्वे मायायाः आधिपत्ये वर्तन्ते, किन्तु यदा स्वभावः अर्थात् स्वरूपे स्थिरभावः वा स्वस्मिन् स्थिरभावः मिलति तदा आत्मनः एवाधिपत्यं तस्मिन् प्रवाहितो भवति। एतदेव अध्यात्म अस्ति। तदध्यात्मतत्त्वस्य पराकाष्ठा समुच्यते। भूतभावोद्भवकरः नाम भूतानां ते भावाः ये किमपि किमपि उद्भावयन्ति अर्थात् प्राणिनां ते संकल्पाः ये सदसत् संस्कारान् जनयन्ति। तेषां विसर्गः अर्थात् विसर्जनं वा तेषां निर्मूलनमेव कर्मणः पराकाष्ठा कथ्यते। एतदेव सम्पूर्णं कर्म यदर्थं योगेश्वरेणोक्तमासीत् स सम्पूर्णकर्म जानाति तत्र कर्म परिपूर्णमस्ति अग्रे न आवश्यकता नाम नियतकर्म। अस्यां स्थितौ यदा हि भूतानां ते भावाः ये किञ्चन किञ्चित् रचयन्ति सदसत् संस्काराणां संग्रहं कुर्वन्ति निर्मान्ति ते भावाः यदा सर्वथा शान्ताः स्युः तदेव कर्मणः सम्पूर्णता अस्ति। अतः परं कर्मविधानस्य न कापि आवश्यकता परिशिष्यते। अतः कर्म किमपि एतादृशं वस्तु अस्ति यद्भूतानां सम्पूर्णसङ्कल्पात् येभ्यः किञ्चिन्न किञ्चित् संस्काराः प्रजायन्ते तेषां शमनं करोति। कर्मणः अर्थः अस्ति आराधना नाम चिन्तनं यत् यज्ञे अस्ति। अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर। यावत् अक्षयभावः न मिलति तावन्नश्वराः सर्वे क्षरभावाः। अधिभूतं नाम अर्थात् भूतानाम् अधिष्ठानानि सन्ति त एव भूतानाम् उत्पत्तेः कारणानि भवन्ति। पुरुषश्चाधिदैवतं नाम प्रकृतेः परश्च यः परमपुरुषः अस्ति स एव अधिदेवः अर्थात् सम्पूर्णदेवानां दैवीसम्पदः अधिष्ठाता अस्ति। दैवीसम्पदः तु अस्मिन् परमदेवे विलीयन्ते। देहधारिषु श्रेष्ठ अर्जुन, अस्मिन् मानवशरीरे अहम् अधियज्ञम् अर्थात् यज्ञानाम् अधिष्ठाता अस्मि।
अतः शरीरेऽस्मिन् अव्यक्तरूपेण स्थितमहापुरुषः एव अधियज्ञम् अस्ति। श्रीकृष्णः आसीदेको योगी यः सम्पूर्णयज्ञानां भोक्ता अस्ति। अन्ततः यज्ञाः तस्मिन् एव प्रविशन्ति। तदेव परमस्वरूपोपलब्धिः। इत्थम् अर्जुनस्य 6 प्रश्नानां समाधानम् अभवत्। इदानीम् अन्तिमः प्रश्नः यत् अन्तकाले भवान् कदापि न विस्मर्यते। अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावम् याति नास्त्यत्र संशयः। योगेश्वरः श्रीकृष्णः कथयति यत् यः पुरुषः प्राणप्रयाणकाले अर्थात् मनसः निरोधे निरुद्धमनसश्च विलयकाले ममैव स्मरणं कुर्वन् शरीरसम्बन्धं त्यक्त्वा पृथक् भवति, स मद्भावम् अर्थात् साक्षात् मम स्वरूपं लभते, नात्र संशयलेशोऽपि। शरीरस्य निधनं शुद्धान्तकालः नास्ति। मरणानन्तरमपि शरीराणां क्रमः पृष्ठानुगमनं करोति। सञ्चित संस्काराणां पृष्ठभूमेः निर्मूले जाते सति मनसः निरोधः भवति। तन्मनश्चापि यदा विलीयते तदेवान्तःकालः स्मृतः। यदनन्तरं पुनः शरीरधारणं न भवति। इदं क्रियात्मकमस्ति। केवलं कथनेन वार्ताक्रमेण च न बुद्धिपथम् आयाति। यावत् वस्त्रवत् शरीरपरिवर्तनं वो भवीति तावत् शरीरस्य समाप्तिः क्व? मनसो निरोधे निरुद्धमनसश्च विलयावसरे जीवत्येव शरीरसम्बन्धस्य विच्छेदो भवति। चेन्मरणोत्तरम् इयं स्थितिः प्राप्तुं सम्भवा स्यात्, तथा श्रीकृष्णोऽपि पूर्णतां न प्राप्नुयात्। स उक्तवान् यत् अनेकजन्मनाम् अभ्यासेन परमात्मानं प्राप्तः ज्ञानी साक्षात् मम स्वरूपः अस्ति। अहं सोऽस्मि, स मय्यस्ति, तस्मिन् मयि च मनागप्यन्तरं न विद्यते। इयं प्राप्तिः जीवति सत्येव। यदा पुनः कदापि शरीरं न मिलेत् स एव अन्तः अस्ति। इदं तु वास्तविकशरीरान्तस्य चित्रणम् अभवत्। यदनन्तरं जन्मग्रहणं न भवति। अपरशरीरान्तः मृत्युः अस्ति, यो लोकप्रचलितः अस्ति। किन्तु अस्य शरीरान्तानन्तरं पुनर्जन्मग्रहणं करणीयं भवति। यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरम् तं तमेवैति कौन्तेय सदा तद्भावभावितः। कौन्तेय, मृत्युसमये मनुष्यः यस्य भावस्य स्मरणं कुर्वन् शरीरं त्यजति तं भावं प्राप्नोति। तत्तु बहु सुलभं वस्तु अस्ति। आजीवनं भौतिकभोगविलासम् आस्वादयेत्, मृत्युसमये भगवन्तं च स्मरेत्। किन्तु श्रीकृष्णः कथयति नेत्थं भवति। सदा तद्भावभावितः नाम तस्यैव भावस्य चिन्तनं कर्तुं पारयति, यस्य भावस्याजीवनं चिन्तनाभ्यासः। स एव भावः
बलादुपतिष्ठते। यस्य भावस्य जीवनपर्यन्तं कुतोऽभ्यासः नान्यथा भवितुमर्हति। अतः तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयम्। अतएव अर्जुन त्वं प्रतिक्षणं मां स्मर युद्धं च कुरु। मयि समर्पित मनसा बुद्ध्या च संयुतो भूत्वा त्वं निस्सन्देहं मां प्राप्स्यसि। निरन्तरं चिन्तनं युद्धं च युगपत् कथं सम्भवः अस्ति? भवितुं शक्नोति यन्निरन्तरचिन्तनस्य युद्धस्यापि। जय कन्हैया लाल की, जय भगवान की इति स्वरूपं भजनगर्भं बाणप्रहारसहितं युद्धमपि प्रचलेत्। किन्तु स्मरणस्य स्वरूपम् अग्रिमे श्लोके स्पष्टं कुर्वन् योगेश्वरः श्रीकृष्णः कथयति, अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन्। हे पार्थ, तस्य स्मरणाय योगस्य अभ्यासेन युक्तेन नाम मम चिन्तनं योगस्य अभ्यासौ परस्परं पर्यायौ स्तः। तेन मां विहाय नान्यत्र चलायमानेन चित्तेन निरन्तरचिन्तनस्य कर्ता परमप्रकाशो दिव्यपुरुषः परमात्मानं समासादयति। कल्प्यताम् इयं लेखनी भगवानस्ति, तदानु नान्यस्य कस्यचिद् वस्तुनः स्मरणं नागच्छेत्। लेखन्याः पुरतः पश्चाच्च पुस्तकादीनि दृष्टिपथमायान्ति चेत् तदा भवतः स्मरणं विखण्डितं जातम्। स्मरणम् एतावत् सूक्ष्मं भवेत् यत् इष्टात् अतिरिक्तम् अन्यस्य कस्यापि वस्तुनः स्मरणं न जायेत। मनसि तरङ्गाः अपि नोत्तिष्ठेयुः, तर्हि स्मरणसमरौ सहैव कथं भविष्यतः? वस्तुतः यदा भवान् सर्वतश्चित्तं समाकृष्य स्वस्यैकस्याराध्यस्य स्मरणे प्रवृत्तः भविष्यति, तदा तस्मिन् समये मायिकप्रवृत्तयः कामक्रोधरागद्वेषाः बाधारूपेण भवन्ति विद्यमानाः। भवान् स्मरिष्यति, किन्तु ताः मायिकप्रवृत्तयः भवतः मानसे मोहोद्वेगं जनयिष्यन्ति। भवतः मनः स्मरणात् चलायमानं कर्तुं कामयिष्यन्ते। एताभ्यः बाह्यप्रवृत्तिभ्यः पारङ्गमनमेव युद्धमस्ति। निरन्तरं चिन्तनेन सहैव युद्धं सम्भवमस्ति। गीतायाः कोऽपि श्लोकः बाह्यघातप्रतिघातस्य समर्थनं न करोति। चिन्तनं कस्य कर्तव्यम्? अत उपरि ब्रवीति श्रीकृष्णः। कविं पुराणमनुशासितारम् अणोरणीयां समनुस्मरेद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात्। तेन युद्धेन सह स पुरुषः सर्वज्ञम् अनादिं सर्वस्य नियन्तारं
सूक्ष्मातिसूक्ष्मं सर्वस्य धारकं पोषकञ्च किन्तु अचिन्त्यं नाम यावत् चित्तस्य तरङ्गमस्ति तावत् स न दृष्टिपथमायाति। चित्तस्य निरोधे विलयकाले चैव यः विदितः भवति तं नित्यप्रकाशस्वरूपम् अविद्यातः परं तस्य परमात्मनः स्मरणं करोति। पूर्वमुक्तं मम चिन्तनं करोति अत्र वदति परमात्मनः चिन्तनं करोति। अतः तस्य परमात्मचिन्तनस्य नाम ध्यानस्य माध्यमस्तत्त्वस्थितः महापुरुषः अस्ति। अस्मिन्नेव क्रमे प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम्। यो निरन्तरं परमात्मनः स्मरणं करोति असौ भक्तियुक्तः पुरुषः प्रयाणकाले नाम मनसः विलीनावस्थासमये योगबलेन अर्थात् तस्य नियतकर्मणः आचरणद्वारा भ्रुकुटिमध्ये प्राणं सम्यक् प्रकारेण स्थापितं कृत्वा प्राणापानौ यथार्थरूपेण समौ विधाय अभ्यन्तरतः नोद्वेगः प्रादुर्भवेत् न च बाह्यतः कोऽपि सङ्कल्प उद्भवेत् सत्त्वरजोस्तमांसि विधिवत् शान्तिं प्राप्नुयुः पुरतः केवलम् इष्ट एव स्थितः स्यात् तस्मिन् काले स अचलमनः स्थिरबुद्धियुक्तः पुरुषः तस्य दिव्यपुरुषस्य परमात्मनः लाभं प्राप्नोति। सततं स्मर्तव्यमस्ति यत् तस्यैवैकस्य परमात्मनः प्राप्तेर्विधानं योगः अस्ति। तदर्थं नियतक्रियायाः समाचरणमेव योगक्रिया समुच्यते। यस्य सविस्तरं वर्णनं चतुर्थे षष्ठे च अध्याये योगेश्वरः श्रीकृष्णः कृतवान्। साम्प्रतं तेनोक्तं निरन्तरं मम स्मरणं कुरु। कथं कुर्याम्? तर्हि अस्यां योगधारणायां स्थिरः सन् करणीयमस्ति। एवम् आचरणकर्ता दिव्यपुरुषं प्राप्नोति यः कदापि न भवति विस्मृतः। अस्य प्रश्नस्य समाधानं सम्पन्नं यद् भवान् नाम परमात्मा प्रयाणकाले केन प्रकारेण अवबोधने समायाति? प्राप्तुं योग्यस्य पदस्य चित्रणं पश्य। यच्चित्रणं गीतायां स्थाने स्थाने दृग्गोचरायते। यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये। वेदविदः अर्थात् अविदिततत्त्वस्य साक्षात्कारं कर्तारः जनाः यं परमपदम् अक्षरं नाम अक्षयं कथयन्ति वीतरागमहात्मानः यस्मिन् परमपदे प्रवेशाय प्रयत्नं कुर्वन्ति यस्य परमपदस्य अभिलाषुकाः ब्रह्मचर्यस्य पालनं विदधति। ब्रह्मचर्यस्य अर्थः जननेन्द्रियमात्रस्य निरोधः न कथ्यते, प्रत्युत ब्रह्म आचरति स ब्रह्मचारी। बाह्यस्पर्शानां मनसा त्यागं विधाय अनवरतं ब्रह्मणः चिन्तनं स्मरणञ्च ब्रह्मचर्यं निगद्यते। यः ब्रह्मदर्शनं कारयित्वा
स तस्मिन् ब्रह्मणि स्थानं दापयित्वा च शान्तः भवति। अनेन आचरणेन केवलम् इन्द्रियसंयमः एव न भवति, प्रत्युत सकलेन्द्रियसंयमः स्वतः पिपूर्ति। इत्थं ये ब्रह्मचर्यस्य आचरणम् आचरन्ति ते यद् हृदये संगृहीतुं योग्यमस्ति, सन्धारणीयमस्ति, तत्पदं त्वां वक्ष्यामि। तत्पदमस्ति किम्? कथं तत्पदं प्राप्यते? अत उपरि योगेश्वरः श्रीकृष्णः समुदीरयति। सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्याधायात्मनः प्राणम् आस्थितो योगधारणा। सर्वेषाम् इन्द्रियाणां द्वाराणि सम्यगवरुध्य वासनाभिः पृथग्भूय मनोहृदये संस्थाप्य ध्यानन्तु हृदये धार्यते, न बहिः पूजा बहिर्न भवति। अतः प्राणस्य अर्थात् अन्तःकरणस्य व्यापारान् मस्तिष्के सुनिरोध्य योगधारणायां स्थितो भूत्वा, नाम योगस्तु सर्वथा धारणीयः न अपरः कश्चिदुपायः, इत्थं स्थितो भूत्वा ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम्। यः पुरुषः ओम इति नाम ओम एतावान् मात्रमेव यो अक्षय ब्रह्मणः परिचायकः अस्ति, तस्य जपं तथा मम स्मरणं कुर्वन् शरीरं परित्यजति, स पुरुषः परमगतिं प्राप्नोति। श्रीकृष्णः एकः योगेश्वरः, परमतत्त्वे स्थितः महापुरुषः, सद्गुरुः आसीत्। योगेश्वरः श्रीकृष्णः समवबोधयत् यत् ओम अक्षय ब्रह्मणः परिचायकः अस्ति, त्वं तस्य जपं कुरु, ध्यानञ्च मम विधेहि। परमपदप्राप्तस्य महापुरुषस्य नाम तदेव भवति यं सः प्राप्तः, यस्मिन् सः विलीनोऽस्ति। अतएव नाम विषये ओम इत्यस्य महत्वम् अवर्णयत्, रूप विषये च स महत्वं प्राकाशयत्। योगेश्वरः कृष्ण कृष्ण जपस्य निर्देशं न ददौ। कालान्तरे भावुकाः जनाः कृष्णस्यापि नाम जपं कर्तुमारेभिरे, स्वश्रद्धानुसारेण च तस्य फलमपि लभन्ते। यथा हि मनुष्यस्य श्रद्धा यत्र स्थिरा भवति, तत्र अहमेव तस्य श्रद्धां पुष्टां करोमि, तथा च अहमेव फलस्य विधानं विदधामि। भगवान् शिवः रामशब्दस्य जपाय दत्तवान् उपदेशं बलञ्च। रमन्ते योगिनः यस्मिन् स रामः। रा और म के बीच में कबीरा रहा लुकाय। रा तथा म इत्यनयोः अक्षरयोः अंतराले कबीरः स्वचञ्चलं मनः रोद्धुम् अभूत् सक्षमः। श्रीकृष्णः ओम इति अक्षरं जपाय प्रेरयति। ओ अहं स ओम, अस्य अयं भावः यत् सा सत्ता ममान्तराले वर्तते। जनाः क्वचित् बहिरन्वेष्टुं प्रवृत्ताः मा भवेयुः। अयम् ओम बीजमन्त्रोऽपि तस्य
परमसत्तायाः परिचयं दत्त्वा शान्तो भवति। वस्तुतः तस्य परमात्मनः सन्ति अनन्तानि नामानि, किन्तु जपार्थं तदेव नाम सार्थकं भवति यत्तु अतीव लघुतरं भवेत्। श्वासे संविशेत् तथा च एकस्यैव परमात्मनः बोधं कारयन् स्यात्। ततः भिन्नासु अनेकदेवीदेवतानाम् अविवेकपूर्णकल्पनासु भ्रान्तो भूत्वा लक्ष्याद्दृष्टिं न अपसारयेत्। पूज्य महाराजाः कथयन्ति स्म, मम रूपं पश्य, श्रद्धानुसारेण च किमपि सार्धद्वयोरक्षरयोर्वा नाम ॐ राम शिव एतेषु नामसु किमपि नाम गृहाण। तस्य चिन्तनं कर्तव्यं, तस्यैव अर्थस्वरूपेष्टस्य स्वरूपस्य ध्यानं विधेयम्। ध्यानं तु सद्गुरोः एव क्रियते। भवान् रामः कृष्णः अथवा वीतरागविषयं वा चित्तं नाम वीतरागमहात्मनाम् अथवा पातञ्जलयोगानुसारं यथाभिमतध्यानाद्वा कस्यापि स्वरूपं हृदये निदधीत। ते अनुभवकाले भवते मेलिष्यन्ति। भवतः समकालीनस्य कस्यचित् सद्गुरोः अभिमुखं प्रेरयिष्यन्ति, येषां मार्गदर्शनेन भवान् शनैश्शनैः प्रकृतिक्षेत्रात् पारं प्राप्स्यति। अहमपि प्रारम्भकाले देवस्यैकस्य नाम कृष्णस्य विराटरूपचित्रस्य ध्यानं करोमि स्म, किन्तु पूज्य महाराजानाम् अनुभवस्य प्रवेशेन सह स शान्तः बभूव। प्रारम्भिकसाधकाः नाम तु जपन्ति, किन्तु महापुरुषस्य ध्यानविषये ऊहापोहमाचरन्ति। ते पूर्वार्जित स्वमान्यतानां पूर्वग्रहं त्यक्तुं न सफलायन्ते। ते कस्यचित् अन्यस्य देवस्य ध्यानं कुर्वन्ति, यस्य ध्यानस्य निषेधं कृतवान् श्रीकृष्णः। अतः पूर्णसमर्पणेन सह कस्यचित् अनुभविनः महापुरुषस्य शरणं प्राप्नुहि। पुण्यपुरुषार्थस्य सबले जाते सति कुतर्काणां शमनं यथार्थक्रियायां प्रवेशं च प्राप्स्यति। योगेश्वर श्रीकृष्णानुसारेण पूर्वोक्तप्रकारेण ओम् इति बीजमन्त्रस्य जपेन परमात्मस्वरूपसद्गुरोः स्वरूपस्य निरन्तरस्मरणेन च मनसः निरोधः विलयश्च सम्पद्यते। तस्मिन्नेव क्षणे च शरीरसम्बन्धस्यापि त्यागः भवति। अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः। केवलं मरणेन एव शरीरम् अनुगमनं न त्यजति। मदतिरिक्तमन्यः कश्चित् चित्ते न स्थिरायते। तदन्यस्य कस्यापि चिन्तनम् अकुर्वन् अनन्यचित्तेन स्थिरः सन् यो अनवरतं मां स्मरति तस्य नित्यं मयि युक्तमनसः योगिनः कृते अलं सुलभोऽस्मि। भवतः सुलभतायाः को लाभः? मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः
संसिद्धिं परमां गताः। ये जनाः सन्ति मयि समर्पिताः दुःखस्य मूलाधारभूतं क्षणभङ्गुरं पुनर्जन्म न लभन्ते प्रत्युत परमसिद्धिम् आसादयन्ति। तात्पर्यमिदं मयि सन्निवेशः तथा च परमसिद्धिप्राप्तिः एकमेव वस्तु अस्ति। केवलं भगवान् एतादृशः अस्ति यं प्राप्य तस्य भगवल्लीनमनसः पुनर्जन्म न भवति। पुनर्जन्मनः सीमा कियती? आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते। अर्जुन, ब्रह्मणः समारभ्य कीटपतङ्गादयः सर्वे सन्ति पुनरावर्तिनः। जन्मग्रहणं तथा मरणम् अस्मिन्नेव क्रमे निखिलं भूमण्डलं चलति अनवरतम्। किन्तु कौन्तेय, मां लब्धवतः पुरुषस्य कदापि जन्म न भवति। धर्मग्रन्थेषु अनेकलोकलोकान्तराणां परिकल्पना परमात्मनः मार्गस्य विभूतीनां बोधं कारयितुं मात्रान्तरिकानुभवस्य प्रकाशनं रूपकं वा अस्ति। अन्तरिक्षान्तराले न कोऽपि एतादृशः महागर्तः विद्यते यत्र मरणानन्तरं कीटाः दंशन्ति, न चैतादृशः कोऽपि विशालः प्रासादः वरीवर्ति यो हि स्वर्गः समुच्यते। वस्तुतः दैवी संपदायुक्त पुरुष एव देवतास्ति। आसुरी संपदायुक्तश्च पुरुषः एव असुरः अस्ति। श्रीकृष्णस्यैव साक्षात् सम्बन्धिनः कंसादयः राक्षसाः बाणासुरादयोः दैत्याः आसन्। देवः मानवः तिर्यक्योनयः एव विभिन्नाः लोकाः सन्ति। श्रीकृष्णानुसारेण अयं जीवात्मा मनसा सहित पंच ज्ञानेन्द्रियैः सह जन्मजन्मान्तराणां संस्काराणाम् अनुसारेण नूतनं शरीरं धारयति। अमरः इति संज्ञा प्राप्ता देवाः अपि मरणधर्माणः सन्ति। क्षीणे पुण्ये मर्त्यलोकं विशन्ति। इतो महती का हानिर्भविष्यति? तद्देवतनुः अपि कस्य हिताय यस्मिन् तनौ सञ्चितं पुण्यमपि समाप्तिं गच्छेत्। देवलोकाः, पशुलोकाः, कीटपतङ्गादिलोकाः भोगलोकाः मात्रं सन्ति। केवलं मानव एव कर्मणां विधायकः अस्ति। यस्य कर्मविधानस्य स मानवः तत्परमधाम यावत् प्राप्तं कर्तुं शक्नोति, यतः पुनरावर्तनं न भवति। यथार्थकर्मणः आचरणं कृत्वा मनुष्यो देवता भवेत्, ब्रह्मणः स्थितिं प्राप्नुयात्। एतत् सर्वं भवितुं शक्नोति, किन्तु स मनुष्यः पुनर्जन्मनस्तावत् न सुरक्षितो भविष्यति यावत् तस्य मनसः निरोधेन विलयेन च सह परमात्मनः साक्षात्कारं कृत्वा तस्मिन्नेव परमपरमात्मभावे स्थितः न भवेत्। उदाहरणार्थम् उपनिषदः अपि अस्य सत्यस्य तथ्योद्घाटनं कुर्वन्ति। यदा सर्वे प्रमुच्यन्ते कामा येस्य हृदि स्थिताः अथ मर्त्यो मृतो भवत्यत्र ब्रह्म समश्नुते इति कठोपनिषत्। यदा
हृदये स्थिताः सम्पूर्णाः कामनाः समूलं नष्टाः भवन्ति तदा मरणधर्माः मनुष्याः अमराः भवन्ति। अत्रैव चास्मिन् संसारे अस्मिन् मानवशरीरे परब्रह्मणः सम्यग् रूपेण साक्षात् अनुभवं कर्तुं सफला भवन्ति। जागर्ति प्रश्नः किं ब्रह्मापि मरणधर्मास्ति? तृतीयाध्याये योगेश्वरः कृष्णः प्रजापतेः ब्रह्मणः सन्दर्भे कथितवान् अस्ति यत् प्राप्तेः अनन्तरं बुद्धिः मात्रं यन्त्रमस्ति, तद्द्वारेण परमात्मैव व्यक्तो भवति। एतादृशानां महापुरुषाणां द्वारा यज्ञस्य संरचना अभवत्। अत्र च कथयति कृष्णः ब्रह्मणः प्रजापतेः स्थितिं प्राप्तकर्तापि पुनरावर्ती अस्ति। योगेश्वरः श्रीकृष्णः किं वक्तुं वाञ्छति? वस्तुतः यैः महापुरुषैः परमात्मा अभिव्यज्यते तेषां महापुरुषाणां बुद्धिः नास्ति ब्रह्म, किन्तु जनानां कृते उपदेशप्रदानकारणात् कल्याणस्य सूत्रपातकारणात् स ब्रह्मत्वेन प्रतिष्ठां लभते। स्वस्मिन् स ब्रह्मा नास्ति, तस्य पार्श्वे तस्य बुद्धिरपि न तिष्ठति। किन्त्वितः पूर्वं साधनाकाले बुद्धिरेव ब्रह्मास्ति। अहंकार शिव बुद्धि अज मन शशि चित्त महान् इति रामचरितमानस। साधारण मनुष्यस्य बुद्धिः ब्रह्मा न भवति। बुद्धिः यदिष्टे प्रवेशं कर्तुं प्रारभते तत एव ब्रह्मणः रचना प्रारम्भा भवति। मनीषिणः यस्य 4 सोपानानि अवर्णयन्। गते तृतीयाध्याये कथितमस्ति स्मरणार्थं पुनरवलोकयितुं शक्यते। ब्रह्मविद्, ब्रह्मविद्वरः, ब्रह्मविद्वरीयान्, ब्रह्मविद्वरिष्ठः। ब्रह्मवित्पदबोध्या सा बुद्धिः अस्ति या ब्रह्मविद्यया संयुक्ता भवेत्। ब्रह्मविद्वरः सा बुद्धिः या ब्रह्मविद्यायां श्रेष्ठा। ब्रह्मविद्वरीयान् येन स ब्रह्मविद्यायां केवलं दक्षतामेव न लभते, प्रत्युत तस्य नियन्त्रकः सञ्चालकश्च सम्भवति। ब्रह्मविद्वरिष्ठपदबोध्यः बुद्धेः तट्तटमस्ति येन इष्टः प्रवाहितः भवति। इष्टः साम्प्रतं क्वचित् पृथगस्ति, ग्रहणकर्तृबुद्धिश्च पृथगेव। सम्प्रति स प्रकृतेः सिम्नि सन्तिष्ठते। इदानीं स्वयं प्रकाशस्वरूपे यदा बुद्धिः नाम ब्रह्म राजते तदा सम्पूर्णभूतचिन्तनस्य प्रवाहः जागृतोऽस्ति। यदा बुद्धिः अविद्यायां निवसति तदा तु सा अचेता अस्ति। एनामेव प्रकाशान्धकारौ रात्रिः दिनञ्च कथयित्वा सम्बोध्यते निरीक्षणीयम्। ब्रह्मणः ब्रह्मविद्वेत्तुः सा श्रेणी अस्ति यस्याम् इष्टः प्रवाहितः भवति। इष्टप्राप्तायां सर्वोत्कृष्टबुद्धौ अपि विद्यायाः दिनम्, अविद्यायाः रात्रिः, विद्यायाः प्रकाशः, अविद्यायाः अन्धकारश्च क्रमशः विद्यमानौ स्तः। अस्यां स्थितौ साधके माया सफला भवति। बुद्धेः प्रकाशकाले अचेतभूताः सचेताः भवन्ति। ते लक्ष्यं द्रष्टुं लगन्ति,
तथा बुद्धौ अविद्यायाः स्थितौ रात्रिप्रवेशकाले सर्वे भूताः भवन्ति अचेताः। बुद्धिः निश्चेतुं न पारयति, स्वरूपोन्मुखं प्रगतिकरणम् अवरुद्धं भवति। इदमेव ब्रह्मणः दिनम्, इयञ्च ब्रह्मणः रात्रिः। दिनस्य प्रकाशे बुद्धेः सहस्राः प्रवृत्तयः ईश्वरस्य प्रकाशं छादयन्ति। अविद्या रात्रौ चेताः सहस्राधिकाः प्रवृत्तयः अचेतावस्थायाः अन्धकारम् आनयन्ति। शुभाशुभयोः विद्याविद्ययोः इत्युभयप्रकारकप्रवृत्तीनां सर्वथा शान्तिङ्गते सति क्रमशः अचेतः रात्रौ विलीनः, सचेतः दिवोत्पन्न उभयविधभूतानां संकल्पे विनष्टे सति तद् अव्यक्तबुद्धेः अपि परं शाश्वतम् अव्यक्तं भावं मिलति, यः कदापि न प्रणश्यति। भूतानाम् अचेतसचेतयोः स्थित्योः निर्मूले सत्येव स सनातनः भावः प्राप्यते। बुद्धेः उपर्युक्तचतुर्धावस्थातः पारगः पुरुषः एव महापुरुषोऽस्ति। तस्यान्तराले नास्ति बुद्धिः। बुद्धिः परमात्मनः यन्त्रसदृशा जाता, किन्तु स जनान् उपदिशति, निश्चयेन प्रेरणां ददाति। अतस्तेन तस्मिन् बुद्धिः प्रतीयते, किन्तु स बुद्धेः स्तरात् पृथक् वर्तते। स परमाव्यक्तभावे स्थितः अस्ति, न भवति तस्य पुनर्जन्म। किन्तु अस्य अव्यक्तस्थितेः पूर्वं यावत् तस्य पार्श्वे स्वबुद्धिः अस्ति, तावत् स ब्रह्मास्ति। इदानीं स पुनर्जन्मनः परिधावेव भ्रमति। एषु तथ्येषु उपरि प्रकाशं प्रसारयन् योगेश्वरः कृष्णः कथयति, सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां तेहोरात्रविदो जनाः। ये जनाः सहस्रचतुर्युगानां समकालं ब्रह्मणः मात्रैकरात्रिं मन्यन्ते, तथैव सहस्रचतुर्युगानां तुल्यां ब्रह्मणः दिवसमेकं मन्यन्ते, ते पुरुषाः समयस्य तत्त्वं यथार्थतः जानन्ति। प्रस्तुतश्लोके रात्रिन्दिवस्य विद्याविद्ययोः च रूपकत्वं द्योतते। ब्रह्मविद्यया संयुक्तबुद्धिः ब्रह्मणः प्रवेशिका कक्षा अस्ति, तथा ब्रह्मविद् वरिष्ठा बुद्धिः ब्रह्मणः पराकाष्ठा कथ्यते। विद्यायाः संयुक्ता बुद्धिः एव ब्रह्मणः दिनमस्ति। यदा विद्या कार्यरता भवति, तथा योगी स्वरूपाभिमुखम् अग्रेसरः भवति। अन्तःकरणस्य सहस्राधिकप्रवृत्तिषु परमात्मनः प्रकाशस्य सञ्चारः भवति। इत्थमेव अविद्यायाः रात्रौ समायातायाम् अन्तःकरणस्य सहस्राधिकप्रवृत्तिषु मायायाः द्वन्द्वः प्रवाहितः भवति। प्रकाशान्धकारयोः इयति परिधिः। अतः परं विद्याविद्ययोश्चर्चा निर्मूलायते। तत्परमतत्त्वं परमात्मसु ज्ञायते। ये जनाः इदं रहस्यं
तत्वतः जानन्ति त एव योगी जनाः कालतत्त्वस्य बोद्धारः यत् कदा विद्यायाः रात्रिर्भवति कदा विद्यायाः दिनं भविष्यति कालस्य प्रभावस्य का अवधिः अथवा समयस्य अनुगमनं कियत्। प्रारम्भिकमनीषीगणाः अन्तःकरणं कदाचित् चित्तनाम्ना कदाचित् बुद्धिनाम्ना सम्बोधयन्ति स्म। कालान्तरे अन्तःकरणस्य विभाजनं मनसि बुद्धौ चित्ते तथा अहङ्कारे चतस्रुषु प्रमुखवृत्तिषु कृतवन्तः। यथार्थतः अन्तःकरणस्य प्रवृत्तयः सन्ति अनन्ताः। बुद्धेः अन्तरालान्तरगते एव विद्यायाः रात्रिर्भवति। तस्यां बुद्धौ विद्यायाः दिनमपि भवति। इदमेव ब्रह्मणः दिवानिशम्। जगद्रूपायाः रात्रौ सर्वे जीवाः भवन्ति अचेताः। प्रकृतौ विचरन्ति तेषां बुद्धिः तत्प्रकाशस्वरूपं न हि द्रष्टुं शक्नोति। किन्तु योगाचरणपरायणाः योगीजनाः अस्मिन् अवसरे जागरणं कुर्वन्ति। ते स्वरूपाभिमुखं वर्तन्ते। यथा तु गोस्वामी तुलसीदासः रामचरितमानसे व्यलिखत् कबहु दिवस मह निबिड़तम कबहु प्रकट पतंग बिनसई उपजई ज्ञान जिमि पाई कुसंग सुसंग इति रामचरितमानसम्। विद्यया संयुक्ता बुद्धिः प्राप्तकुसंगा अविद्यायां परिणता भवति। पुनः सुसंगेन तस्यामेव बुद्धौ विद्यायाः संचारो भवति। अयम् आरोहावरोहः पूर्तिपर्यन्तं न त्यजति। पूर्तेः अनन्तरं न बुद्धिः न ब्रह्मा न रात्रिः न दिनम्। एतदेव ब्रह्मणः निशादिवसयोः रूपकम् अस्ति। न सहस्राधिकवर्षस्य लम्बायमाना रात्रिः भवति न च सहस्राधिकचतुर्युगानां परिमाणकं दिनं भवति। न च कुत्रापि चतुर्भिर्मुखैः युक्तो न कोऽपि ब्रह्मा अस्ति। पूर्वं वर्णिताः बुद्धेः चतस्रः क्रमिकाः अवस्थाः एव ब्रह्मणः चत्वारि मुखानि सन्ति। तथा च अन्तःकरणस्य चतस्रः प्रवृत्तयः ब्रह्मणः चत्वारः युगाः कथ्यन्ते। रात्रिन्दिवमेतासु प्रवृत्तिषु जायन्ते। ये पुरुषाः एतस्य दिवानिशस्य भेदं तत्त्वेन जानन्ति ते एव योगिजनाः, कालस्य भेदज्ञाः। यत् कालः कियत् यावत् पृष्ठानुगमनं करोति कश्च पुरुषः कालादपि अतीतः वर्तते। रात्रिदिनयोः अविद्याविद्ययोः भविष्यमाणं कार्यं योगेश्वरः श्रीकृष्णः सुस्पष्टं करोति। अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके। ब्रह्मणः दिनस्य प्रवेशकाले अर्थात् दैवी सम्पदः विद्यायाः प्रवेशकाले सर्वे प्राणिनः अव्यक्तबुद्धौ जाग्रति। रात्रेः प्रवेशकाले च तस्मिन् अव्यक्ते अदृश्यबुद्धौ च जागृतेः सूक्ष्मतत्त्वानि
भवन्ति अचेतनानि। ते प्राणिनः अविद्यायाः रात्रौ स्वरूपं सुस्पष्टं न अवलोकयन्ति, किन्तु तेषाम् अस्तित्वं विद्यमानं प्रतिष्ठते। जागरणस्याचेतनस्य च भवितुं माध्यमम् इयं बुद्धिः अस्ति, या सर्वेषु प्राणिषु अव्यक्ता विद्यमाना सती न दृष्टिगोचरायते। भूतग्रामः स एवायम् भूत्वा भूत्वा प्रलीयते रात्र्यागमेव च पार्थ प्रभवत्यः रागमे। हे पार्थ, सर्वे प्राणिनः इत्थं प्रकारेण जागृताः भूत्वा प्रकृत्या विवशाः भवन्तः अविद्यारूपायां रात्रौ समायातायां भवन्ति अचेताः। ते न द्रष्टुं पारयन्ति यन् ममास्ति किं लक्ष्यम्। दिनस्य प्रवेशकाले ते पुनः जागृताः भवन्ति। यावत् बुद्धिः अस्ति तावत् बुद्धेरन्तराले विद्यायाः अविद्यायाश्च क्रमः चलति एव। तावत् स साधकः एव अस्ति, न तु महापुरुषः। परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यः सः सर्वेषु भूतेषु नश्यत्सु न विनश्यति। एकतस्तु ब्रह्मा अर्थात् बुद्धिः अव्यक्ता अस्ति, नेन्द्रियैः द्रष्टुमर्हा। इतश्चापि परतः सनातनाव्यक्तभावः विराजते, यः भूतेषु नष्टेषु अपि न नश्यति। अर्थात् विद्यायां सचेतः अविद्यायाञ्च अचेतः। दिवोत्पन्नः निशाविलीन एव मुक्तभावयुते अव्यक्ते ब्रह्मणि निर्मूले सति स सनातनाव्यक्तभावो मिलति, यो न कदापि नश्यति। बुद्धौ सम्भाव्यमानौ द्वौ आरोहावरोहौ यदा नश्यतः तदा सनातनाव्यक्तभावः मिलति, यो मम परमधाम अस्ति। यदा सनातनाव्यक्तभावः प्राप्तो भूतः तदा बुद्धिरपि तस्मिन् भावे मिश्रिता भवति, तं भावमेव धारणं करोति। अतएव सा बुद्धिः स्वयं तु क्षीयते, तस्य स्थाने च सनातनाव्यक्तभावः परिशिष्यते। अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिम् यं प्राप्य न निवर्तन्ते तद्धाम परमं मम। तं सनातनाव्यक्तभावम् अक्षरम् अर्थात् अविनाशिनं ब्रुवन्ति, तमेव परमगतिं कथयन्ति। तदेव मम परमधाम अस्ति, यं लब्ध्वा मानवः पृष्ठं नायाति। अर्थात् तस्य पुनर्जन्म न भवति। अस्य सनातनाव्यक्तभावस्य प्राप्तेः विधानं वर्णयति। पुरुषः स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततम्। पार्थ,
यस्य परमात्मनः अंतर्गताः सर्वे जीवाः सन्ति, येन सम्पूर्णं जगद्व्याप्तमस्ति, सनातनाव्यक्तभाववान् सः परमपुरुषः अनन्यभक्त्या प्राप्तं कर्तुं योग्यः अस्ति। अनन्यभक्तेः तात्पर्यमस्ति यत् परमात्मातिरिक्तम् अन्यस्य कस्यापि स्मरणं न कुर्वन् परमात्मनि युज्येत। अनन्यभावेन संलग्नानां पुरुषाणामपि कियत् यावत् पुनर्जन्मनः अवधौ स्थितिः, कदाच ते पुनर्जन्मनः अतिक्रमणं करिष्यन्ति। अत उपरि ब्रवीति योगेश्वरः श्रीकृष्णः। यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ। हे अर्जुन, यस्मिन् काले शरीरं परित्यज्य इतो गताः योगिजनाः पुनर्जन्म न प्राप्नुवन्ति, यस्मिन् काले च देहत्यागानन्तरं पुनर्जन्म लभन्ते, इदानीमहं तयोः कालयोः वर्णनं करोमि। अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जनाः। शरीर संबंध त्यागं कुर्वति समये यस्य समक्षं ज्योतिर्मयः अग्निः प्रज्वालितः स्यात्, दिनस्य प्रकाशः प्रसृतो भवेत्, सूर्यः च अचिक्यमानां दीप्तिं स्रवेत्, शुक्लपक्षस्य चन्द्रः वृद्धिं गतः स्यात्, उत्तरायणस्य निरभ्रमाकर्षकं मनोहरञ्च आकाशं भवेत्, तस्मिन् काले प्रयाणकर्तारः ब्रह्मवेत्तारः योगिजनाः ब्रह्म प्राप्नुवन्ति। अग्निः ब्रह्मतेजसः प्रतीकोऽस्ति। दिनं विद्यायाः प्रकाशः समुच्यते। शुक्लपक्षः निर्मलतायाः द्योतकः। विवेकं, वैराग्यं, शमः, दमः, तेजः, प्रज्ञा च इमानि षडैश्वर्याणि एव षण्मासाः सन्ति। ऊर्ध्वरेतसः स्थितिः एव उत्तरायणमस्ति। प्रकृतितः सर्वथा पराङ्मुखाः इत्युक्तावस्थायां गन्तारः ब्रह्मवेत्तारः योगीजनाः ब्रह्म समासादयन्ति। तेषां पुनर्जन्म न भवति। किन्तु अनन्यचित्तेन संलग्नाः योगीजनाः चेत् पूर्वोक्तमालोकं न प्राप्नुयुः। येषां साधना सम्प्रति अस्ति अपूर्णा, तेषां किं भवति? अत उपरि कथयति श्रीकृष्णः। धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनम् तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते। यस्य प्रयाणकाले धूम्रस्य विस्तारः प्रसारश्च भवेत्, योगाग्निः स्यात्, नाम अग्निः यज्ञप्रक्रियायां प्राप्ताग्निस्वरूपः स्यात्। किन्तु खमण्डलं धूम्रायितं भवेत्, अविद्यायाः निशा भवेत्, गाढम् अन्धतमः स्यात्, चन्द्रमाः क्षीणतां गच्छन् स्यात्, कालिमायाः बाहुल्यं भवेत्, षड्विकारैः नाम
कामक्रोधमदलोभमोहमात्सर्यादिभिः युक्तः दक्षिणायनः अर्थात बहिर्मुखी स्यात्, प्रवृत्तिः परमात्मप्रवेशात् बहिर्भूता स्यात्, एतादृशे काले कृतप्रयाणस्य योगिजनस्य पुनर्जन्म भवति। किं तर्हि विनष्टे शरीरे तस्य योगिनः साधनापि विनष्टा भवति? अत उपरि प्रवदति श्रीकृष्णः। शुक्लकृष्णे गतीहेते जगतः शाश्वते मते, एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः। उपरि वर्णितौ शुक्लकृष्णाविति गतिः प्रकारद्वयं शाश्वतमस्ति, अर्थात् साधनस्य कदापि न भवति विनाशः। एकः शुक्लावस्थायां प्रयाणकर्ता पुनः पृष्ठानुवर्तिनीं गतिं न प्राप्नोति। अपरावस्थायां यस्यां प्रकाशः क्षीणायितः कालिमा दोषो विराजते, तादृशावस्थायां कृतप्रयाणः पुरुषः पुनः पृष्ठम् अनुवर्तते, नाम जन्म गृह्णाति। यावत् पूर्णप्रकाशं न मिलति तावत् भजनं परमावश्यकम्। प्रश्नः पूर्णताङ्गतः। साधनोपरि पुनः प्रकाशं प्रस्तौति। नैते सृति पार्थ जानन् योगी मुह्यति कश्चन, तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन। हे पार्थ, अनेन प्रकारेणोक्तं तत्पथं समवबुध्य कोऽपि योगी न भवति मोहितः। स जानाति पूर्णप्रकाशलाभे सति ब्रह्मप्राप्तिः सुनिश्चिता। क्षीणप्रकाशेऽपि मिलिते सति पुनर्जन्मयोगे साधनानां नाशो न भवति। उभे गति शाश्वती। अतः अर्जुन, त्वं सर्वकालेषु योगयुक्तो भव, अर्थात् निरन्तरं साधनं साधय। वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम्, अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम्। उपरि विवेचित विधिना अक्षरतत्त्वं साक्षात्कारसहितं सम्यक् हृदयङ्गमीकृत्य न तु केवलं मत्वा योगी वेदयज्ञतपसां दानादीनाञ्च पुण्यफलं निस्सन्देहरूपेण समुल्लङ्घयति, सनातनपरमपदञ्च आसादयति। अविदितपरमात्मनः साक्षात्कारस्वरूपं ज्ञानं वेदः समुच्यते। तद् अविदितं तत्त्वं यदा भवेत् विदितं तद् इदानीं कं को जानीयात्। अतः तत्तत्त्वस्य ज्ञानानन्तरं वेदस्य अपि प्रयोजनं निरस्तं भवति। कुतो हि ज्ञाता नास्ति भिन्नः। यज्ञस्य आराधनायाः क्रिया आसीत् अनिवार्या, किन्तु यदा तत्परमात्मतत्त्वं विदितमभूत् तदा किमर्थं भजनं कुर्याम्। मनसा सहितमिन्द्रियसमूहमभिलक्ष्य तेषां तापनं तपः कथ्यते। सिद्धे लक्ष्ये किमर्थं तपः विधेयम्। मनसा वाचा कर्मणा च सर्वतो भावेन समर्पणं दानं स्मृतम्। एतेषां सर्वेषां
पुण्यफलं परमात्मप्राप्तिः अस्ति। इदानीं फलमपि पृथग् न वर्तते, अतो हि एतेषां नेदानीं काप्यवश्यकता। स योगी यज्ञः तपः दानादिप्रभवं फलम् अतिक्रमते, स परमं पदं लभते। निष्कर्षः: अस्मिन् अध्याये पञ्चप्रमुखबिन्दूनामुपरि विचारः कृतः। येषु सर्वप्रथमः विचारः सप्तमाध्यायस्य अन्ते योगेश्वर श्रीकृष्णद्वारेण बीजारोपितप्रश्नान् सुस्पष्टरूपेण ज्ञातुम् इच्छया अस्य अष्टमाध्यायस्य आदौ धनञ्जयः 7 प्रश्नान् उपस्थितान् अकरोत्। यद् भगवन् यस्य वर्णनं परमतत्त्वरूपेण भवता कृतं, किं तद् ब्रह्म, तद् अध्यात्म च किं, तत् सम्पूर्णकर्म किम्, अधिदैवमधिभूतम् अधियज्ञं च कानि, तथा अन्तिमे समये भवान् कथं ज्ञातुं शक्यते, येन भवतः विस्मरणं कदापि न भवति, अर्थात् भवतः स्मरणम् अखण्डं भवेत्। श्रीकृष्णः प्राबोधयत् यत् यस्य न कदापि विनाशः तद् ब्रह्म समुच्यते। स्वस्य आत्मनः बोधकारकं ज्ञानम् अध्यात्मविज्ञेयम्, येन ज्ञानेन जीवः मायायाः साम्राज्यात् बहिर्भूय आत्मनः साम्राज्ये प्रविशति। तज्ज्ञानम् अध्यात्मनाम्ना प्रमाणितम् अस्ति। भूतानां ते भावाः ये शुभाशुभसंस्कारं जनयन्ति, तेषां भावानां निर्मूलनं कर्मणः सम्पूर्णता कथ्यते। अतः परं कर्मविधानस्य आवश्यकता न भवति। कर्म किमप्येतादृशं वस्तु अस्ति यत् संस्काराणाम् उद्गमम् एव उन्मूलयति। अनेनैव प्रकारेण क्षरभावः अधिभूतं समुच्यते, अर्थात् नष्टस्वभावा भावाः एव भूतोत्पत्तिकारकाः भवन्ति। ते एव भूतानाम् अधिष्ठातारः सन्ति। परमपुरुष एव अधिदैवम् अस्ति। तस्मिन् दैवीसम्पदः भवन्ति विलीनाः। अस्मिन् शरीरे संस्थितः अधियज्ञरूपेण अहमेवास्मि, अर्थात् यस्मिन् यज्ञाः विलीयन्ते सः अहमेवास्मि, यज्ञस्य अधिष्ठातास्मि। स मम स्वरूपं प्राप्नोति, अर्थात् भगवान् कृष्णः अपि आसीत् एकः योगी। अधियज्ञः कश्चित् एतादृशः पुरुषः अस्ति य अस्मिन् शरीरे निवसति, न तु बहिः। अन्तिमः प्रश्नः आसीत् यद् अन्तिमे समये भवान् केन प्रकारेण ज्ञातुं शक्यते। तेनोक्तं यत् ये योगिजनाः निरन्तरं मां स्मरन्ति, मदतिरिक्तं कस्यापि वस्तुनः चिन्तनं न विदधति, एवं कुर्वाणाः ये शरीरसम्बन्धं मुञ्चन्ति, ते साक्षात् मम स्वरूपं लभन्ते। येभ्यः अन्ततः अपि मम स्वरूपं प्राप्तं भवति। शरीरस्य मृत्युना सह इयम् उपलब्धिः भवति नेत्थम्। मरणानन्तरमेवोपलब्धिः सुनिश्चिता चेत् तर्हि श्रीकृष्णः पूर्णो भवितुं न क्षमः। अनेकेषु जन्मसु साधनां विधाय प्राप्तकर्ता ज्ञानी तस्य स्वरूपं न भवितुं शक्नुयात्। मनसः सर्वथा निरोधः, निरुद्धस्य मनसः अपि विलयः एव अन्तकालः अस्ति, यत्र पुनः शरीरोत्पत्तेः माध्यमः शान्तः भवति। तस्मिन् समये स परमभावे प्रवेशं लभते, तस्य पुनर्जन्म न भवति।
अस्याः प्राप्तेः कृते तेन स्मरणस्य विधानं कथितं यत् अर्जुन निरन्तरं मम स्मरणं युद्धं च कुरु। स्मरणं युद्धं चोभयं युगपत् कथं भविष्यति? कदाचिदेवं भवेत् यत् जयगोपाल हे कृष्ण इत्युच्चारयन् दण्डप्रहारोऽपि भवेत्। स्मरणस्य स्वरूपं स्पष्टं कृतवान् यत् योगधारणायां स्थिरः भवन् मदतिरिक्तम् अन्यस्य कस्यचित् वस्तुनः स्मरणम् अकुर्वन् निरन्तरं मां स्मर। यदा स्मरणं यत् सूक्ष्ममस्ति तर्हि युद्धं कः करिष्यति? मन्यताम् इदं पुस्तकं भगवान् अस्ति, तदा अस्य पुस्तकस्य पार्श्वद्वये स्थितं वस्तु तथा पुरतः समुपविष्टान् जनान् तथा अपरं पूर्वपरिचितं किमपि वस्तु संकल्पेन आगच्छेत् न दृष्टिपथं प्रविशेत्। यदि किमपि वस्तु दृश्यते तदा नास्ति स्मरणम्। एतादृशे स्मरणे युद्धं कीदृशम्? वस्तुतः यदा भवान् एतादृशनिरन्तरस्मरणे प्रवृत्तः भविष्यति तदा तस्मिन् क्षणे युद्धस्य यथार्थस्वरूपम् उपस्थितं भवति। तस्मिन् समये मायिकप्रवृत्तयः बाधारूपेण प्रत्यक्षं वर्तन्ते। कामक्रोधरागद्वेषादयः दुर्जयाः शत्रवः सन्ति। इमे शत्रवः स्मरणे बाधाम् उत्पादयन्ति। तेभ्यः पारङ्गमनं तु युद्धमस्ति। एतेषां शत्रूणां समूलम् उन्मूलने जाते व्यक्तिः पराङ्गतिं प्राप्नोति। इमां परमगतिं प्राप्तुं हे अर्जुन त्वम् ॐ इत्यस्य जपं कुरु। ध्यानञ्च मम विधेहि। अर्थात् कृष्णः एको योगी आसीत्। नामरूपञ्च आराधनायाः कुञ्जिके स्तः। योगेश्वरः श्रीकृष्णः अमुमपि प्रश्नं गृहीतवान् यत् पुनर्जन्म किमस्ति? तस्मिन् पुनर्जन्मनि के समायान्ति? तेनोक्तं यत् ब्रह्मणः समारभ्य यावन्मात्रं जगत् तत्सर्वं पुनर्जन्माधीनम्। एतेषाञ्च समाप्तौ अपि मम परमाव्यक्तभावस्तथा तस्मिन् भावे स्थितिः समाप्ता न भवति। अस्मिन् योगे प्रविष्टानां पुरुषाणां द्वे गती भवतः। प्रथमा गतिस्तु सा या पूर्णप्रकाशं सम्प्राप्य षडैश्वर्यसम्पन्नम् ऊर्ध्वरेताः कथ्यते। यत्र लेशमात्रमपि न्यूनता न वर्तते। एवं गतियुतः योगी परमगतिं प्राप्नोति। यदि तस्मिन् योगकर्तरि लेशमात्रमपि न्यूनता वर्तते, कृष्णपक्षस्य सदृशकालिमायाः सञ्चारः अस्ति इति स्थितौ शरीरस्य समाप्तिकाले योगी पुनर्जन्म धत्ते। सः सामान्यजीवानामिव जन्ममरणचक्रे न बध्नाति, प्रत्युत जन्म गृहीत्वा अग्रिमावशेषां साधनां पूरयति। इत्थम् अग्रे जन्मनि पूर्वक्रियातः अग्रे चलित्वा असौ अपि योगी तत्रैव प्राप्नोति यस्य नाम परमधाम अस्ति। पूर्वमपि कृष्णेन उक्तमस्ति यत् अस्य अल्पमपि साधनं जन्ममरणयोः महद्भयादुद्धारं कृत्वैव विरमति। उभौ पन्थानौ शाश्वतम् अनश्वरञ्च स्तः। इमं रहस्यं सम्यगवबुध्य कोऽपि पुरुषः योगाच्चलायमानः न भवति। अर्जुन, त्वं योगी भव। योगी वेदयज्ञतपोदानानामपि पुण्यफलम् उल्लङ्घयति परमगतिं च लभते। अस्मिन् अध्याये
स्थाने स्थाने परमगतेः चित्रणं कृतं विद्यते। अव्यक्ताक्षयाक्षरस्य नाम्नः यस्य सम्बोधनं कृतं, यस्य कदापि क्षयः विनाशश्च वा न भवति। अतः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगः नाम 8मोऽध्यायः। इति श्रीमत्परमहंसपरमानन्दस्य शिष्येण स्वामिना अडगडानन्दकृते श्रीमद्भगवद्गीतायाः यथार्थगीताभाष्ये अक्षरब्रह्मयोगो नाम 8मोऽध्यायः। हरिः ॐ तत्सत्।